श्रीगुरुभ्यो नमः। हरि ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ईह विराहितायै नमः. श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दम् 6 अध्यायम् 6 वृत्रन् वधम्. ओं नमः चण्डिकायै. व्यासोवाच एवं प्राप्तवरा देव ऋषयश्च तपोधनाः तदृशस्तत्र तद्वृत्रं ज्वलन्तमिव तेजसा दक्षयन्तमिव लोकां स्त्रीन् ग्रसन्तमिव चामरान् ऋषयोत तदोभ्येत्य वृत्रमूचु प्रियं वचः देवकार्यार्थसिद्ध्यर्थं सामयुक्तं रसात्मकं ऋषयो ऊचुः वृत्र वृत्र महाभाग सर्वलोकभयङ्कर व्याप्तं त्वयैतत् सकलं ब्रह्माण्डमखिलं किल शक्रेण तव वैरं यत् तत्तु सौख्यविघातकम्. युवयोर्दुःखदं कामं चिन्तावृद्धिकरं परं न त्वं स्वपिषि सन्तुष्टो न चापि मघवा तथा सुखं स्वपिति चिन्तार्थ यद्वैरिजं भयं युवयोर्युध्यतो कालो व्यतीतस्तु महानिह पीड्यन्ते च प्रजा सर्वा सदैवासुरमानवाः संसारे त्रिसुखं ग्राह्यं दुःखं हेयमिति स्थितिः न सुखं कृतवैरस्य भवतीति विनिर्णयः सङ्क्रामरसिकासूराः प्रशंसन्ति न पण्डिताः युद्धं शृङ्गारचतुरा इन्द्रियार्थविघातकं पुष्पैरपि न योद्धव्यं किं पुनः निशितैशरैः दैवातेन विधिज्ञात्वा न योद्धव्यं कदाचन कालेत भोजनं स्नानं शय्यायां शयनं तथा परिचर्या परा भार्या संसारे सुखसाधनं किं सुखं युध्यत शङ्के बाणवृष्टिभयङ्करे कट्कपातादिरौद्रे च तथा रातिसुखप्रदे सङ्ग्रामे मरणात् स्वर्ग सुखप्राप्तिरिति स्फुटं प्रलोभनपरं वाक्यं नोदनार्थं निरर्थकं चित्वा देहं व्यतां प्राप्य श्रीकालकरटादिभिः पश्चात् स्वर्गसुखावाप्तिं को वा वाञ्छति मन्दतीः सख्यं भवतु ते वृत्र शक्रेण सह नित्यदा अवाप्स्यसि सुखं त्वम् सुखवासं गमिष्यामः शान्ते अधुनैव वां सङ्ग्रामे युवयोर्धीर वर्तमाने दिवानिशं पीड्यन्ते मुनयः सर्वे गन्धर्वा किन्नरा नराः सर्वेषां शान्तिकामानां सख्यमिच्छामहे वयं मुनयस्त्वं च शक्रश्च प्राप्नुवन्तु सुखं किल मध्यस्थाश्च वयं वृत्र युवयो सख्यकारणे शपथं कारयित्वात्र योजयामो मितप्रियं शक्रस्य शुभदान् कृत्वा यथोक्तं च तवाग्रतः चित्तं ते प्रीतिसंयुक्तं करिष्यति तु साम्प्रतं सत्यधारा नूनं सत्येन च दिवाकरः तपत्ययं यथा कालं वायुः सत्य तस्मात् सत्येन सख्यं वा भवद्वद्य यथा सुखम् एकत्र शयनं क्रीडा जलकेलिसुखासनं युवाभ्यां सर्वथा कार्यं कर्तव्यं सख्यमेत्य च व्यासोवाच महर्षिवचनं श्रुत्वा तानुवाच महामतिः अवश्यं भगवन्तो मे माननीया तपस्विनः भवन्तो मुनयः क्वापि न मिथ्यावादिनो भृशं सदाचारा सुशान्ताश्च न वितुश्चलकारणं कृतवैरेषटे स्तब्धे कामुके च गदद्विषे निर्लज्जेनैव कर्तव्यं सख्यं मतिमता सदा निर्लज्जोऽयं दुराचारो ब्रह्मः लम्पटः न विश्वासस्तु कर्तव्यः सर्वदैवेदृशे जने भवन्तो अनभिज्ञास्तु शान्तत्वात् नामतिवादिनां मुनयौ ऊचु ऐन्तु कृतस्य भोक्ता वै शुभस्य त्वशुभस्य च द्रोहं कृत्वा कुतः शान्तिमाप्नुया नष्टचेतनः न विश्वासगादा कर्तारो नरकं यान्ति निश्चयं दुःखं च समवाप्नोति नूनं विश्वासघातकः निष्कृति ब्रह्महन्तॄणां सुरापानां च निष्कृतिः विश्वासघादिनां नैव मित्रद्रोहं कृतामपि
तथापि समयं ब्रूहि सर्वज्ञ यथा ते चेतसि ध्रुवं तेनैव समयेनाद्य सन्ति स्यादुभयो किल वृत्रोवाच न एवं मे रोचते सन्धिः शक्रेण सह नान्यथा व्यासोवाच ऋषयस्तं तदा प्राहो भाडमित्येव चादृतान् समयं श्रावयामासु तत्र नीयसुरेश्वरम् इन्द्रोऽपि शपथंस्तत्र चकार विगतज्वरः साक्षिणां पावकं कृत्वा मुनीनां सन्निधौ किल वृत्रत्तु वचनैस्तस्य विश्वासमगमत्तदा बभूव मित्रवच्चक्रे सहचर्या परायणः कदाचिन्नन्दने चोभौ कदाचित् कन्दमादने कदाचित् वदते तीरे मोदमानौ विचेरतु एवं कृते च सन्धाने वृत्रप्रमुदितो भवति शक्रोऽपि वदकामस्तु तदुपायान एवं चिन्तयतस्तस्य कालसमभिवर्तत विश्वासं परमं प्राप वृत्रशक्रेति दारुणे एवं कतिचिदप्तानि गदानि समये कृते वृत्रस्य मरण उपायान् मनसीन्द्रोऽप्यचिन्तयत् त्वष्टै गदासुतं प्राह विश्वस्तं पाकशासने पुत्रवृत्र महाभाग शृणु मे वचनं हितं न विश्वासत् कर्तव्यः कृतवैरे कथञ्चन मघवा कृतवैरस्ते सदासूया परैः लोपान् मत्तो त्वशेरतः परदुःखोत्सवान्वितः परदारलम्पटश्च पापबुद्धिप्रतारकः रन्ध्रान्वेषिद्रोह परो मायावी मदगर्वितः सप्तकृत्वः क्रन्तमानमनातुरः तस्मात् पुत्र न कर्तव्यो विश्वासस्तु कथञ्चन कृतपापस्य कालज्जा पुनः पुत्र प्रकुर्वतः व्यासोवाच एवं प्रपोदितः पितरः वचनैः हेतुसंयुतैः न बुबोध तथा वृत्र आसन्न मरण किल स कदाचित् समुद्रान्ते तमपश्यन् महासुरं सन्ध्याकाल उपावृत्ते मुहूर्ते अतीव दारुणे ततः सञ्चिन्त्य मघवा वरदानं महात्मनं सन्त्येयं वर्तते रौद्र न रात्रे दिवसो न च हन्तव्योऽयं मया चाद्य फलेनैव न संशयः एकाकी विजने चात्र सम्प्राप्त समयोचितः एवं विचार्य मनसा तत्र जगाम भगवान् अदृश्य पुरुषोत्तमः वज्रमध्ये प्रविश्यासौ संस्थितो भगवान् हरिः इन्द्रो बुद्धिं सकाराशु तदा वृत्रवतं प्रति इति सञ्चिन्त्य मनसा कथं हन्यां रिपुं रणे अजेयं सर्वथा सर्वदेवैश्च दानवै तथा यति वृत्रं न हन्यद्य वञ्चयित्वा महाबलं न श्रेयो मम नूनं स्यात् सर्वथा रिपुरक्षणात् अपाम्पेनं तथा पश्यत् समुद्रे पर्वतोपमं नायं शुष्को न चार्ध्रोऽयं न च शस्त्रमिदं तदा अपाम्पेनं तदा शक्रो जग्राह किल लीलया परां शक्तिं च सस्मार भक्त्या परमयायुधः स्मृतमात्र वज्रं तदावृतं तत्र चकार हरिसंयुतं फेनावृतं पविं तत्र चक्रचिक्षेपतं प्रति सहसा निपपादाशु वज्राहतैवाचलः वासवस्तु प्रहृष्टात्मा बभुव निगते तदा ऋषयश्च महेन्द्रं तमस्त्वान् विविधैस्तवैः हतशत् शक्रु प्रहृष्टात्मा वासवः सह दैवतैः देवीं सम्पूजयामास यत्प्रसादात् ततो रिपुः प्रसादयामास तदा स्तोत्रै नानाविधैरपि देवोद्याने पराशक्ते प्रासादमकरोत्तरी पद्मरागमयीं मूर्तिं स्थापयामास वासवः त्रिकालं महतीं पूजां शक्रुः सर्वेऽपि निर्जरा विष्णुं त्रिभुवनश्रेष्ठं पूजयामास वासवः ततो हते महावीर्ये वृत्रे देवभयङ्करे प्रभवौ च शिवो वायुः जगृषुर्देवताः
देवता तथा हते तस्मिन् स गन्धर्वा यक्ष राक्षस किन्नराः इत्थं वृत्रपराशक्ति प्रवेशयुतपेनतः तया कृतविमोहाच्च शक्रेण सहसा हतः ततो वृत्रनिहन्त्रीति देवी लोकेषु गीयते शक्रेण निहतवाच्च शक्रेण हत उच्यते इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रयां संहितायां षष्ठस्कन्धे षट्मनेन्द्रेण पेन द्वारा पराशक्ति स्मरणपूर्वकं वृत्रहननवर्णनं नाम षष्ठोऽध्यायः। ओम श्री जगदम्बार्पणमस्तु।